विन्दति भवत्यरोगद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बुद्ध्यो मुच्येत बन्धनात् भयान्मुच्येतु भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्यासु पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवश्रयो मत्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेवभक्तानामशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधि भयं नैवोपजायते इमं स्तवम् अधीयाना श्रद्धा भक्तिसमन्वितः युज्येतात्मा सुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे दौश्चन्द्रार्कन